रिकुन्तलभरम् सिंहासनाध्यासीनम् स्फूर्जत्पत्र सुक्लिप्तकुण्डलमतिशिश्वासभृत्यूर्द्वयम् नीलक्षौमावसम् नवीनजलदशामम् प्रभासत्यक स्फायत्पार्श्वयुगम् सगलाकल्पं स्मरेदार्यकम् नमः ॐ नियतिरूपिणे नमः ॐ शशाङ्गाय नमः ॐ प्रणवाय नमः ॐ महते नमः ध्याननिष्टाय नमः ॐ कृशाङ्गाय नमः ॐ सौम्याय नमः ॐ आनन्दाय नमः ॐ तेजूरूपिणे नमः ॐ पञ्जास्याय नमः ॐ प्रभुममूर्तये नमः ॐ योगस्थाय नमः ॐ प्राणात्मने नमः ॐ ज्वालायुक्ताय नमः ॐ ज्ञानिने नमः ॐ अग्निने नमः ॐ प्राकाराय नमः ॐ अङ्गस्ताय नमः शृङ्गरूपिणे नमः ॐ योनिस्ताय नमः ॐ पत्रा नमः ॐ भ्रमराय नमः ॐ चिन्ताङ्गाय नमः ॐ चिन्तामणये नमः ॐ चिक्षक्त्यै नमः ॐ प्रभावदये नमः ॐ नृत्तप्रियाय नमः ॐ मधुरभाषणाय नमः ॐ चन्द्राय नमः ॐ केसराय नमः ॐ विश्रुदाय नमः ॐ शक्तिसमेताय नमः ॐ शास्त्रसहिताय नमः ॐ विष्णुपुत्राय नमः ॐ महनीयाय नमः ॐ सत्यरूपाय नमः ॐ सत्यवृताय नमः ॐ दृढाय नमः ॐ कुण्डलीशाय नमः ॐ स्थानाय नमः ॐ केशवाय नमः ॐ कूर्माय नमः ॐ वश्यरूपिणे नमः ॐ नादप्रियाय नमः ॐ ॐकाराय नमः ॐ वेदमार्गरदाय नमः ॐ ऋग्वेदाय नमः ॐ अन्तर्गताय नमः ॐ सामघोषाय नमः ॐ चमत्काराय नमः ॐ प्रधानाय नमः ॐ सत्स्वरूपाय नमः ॐ सते नमः ॐ पञ्चग्रामिणे नमः ॐ फणिताय नमः ॐ दनदानिने नमः ॐ सर्वाङ्गाय नमः ॐ वभुषे नमः ॐ द्वितीयाय नमः ॐ नृत्तदृश्याय नमः ॐ मन्मदशत्रवे नमः ॐ रहत्साक्षिणे नमः ॐ त्रिस्तानपूजकाय नमः ॐ सप्तलोकाभिदायिने नमः ॐ वर्गदात्रे नमः ऋणमोचकाय नमः ॐ पुण्याय नमः ॐ वर्धकाय नमः ॐ पुञ्जरीकाय नमः ॐ केशिघ्नेहुं नमः ॐ फट्काराय नमः ॐ वसुमद्योगाय नमः ॐ प्रसन्नाय नमः ॐ हुम्फट् नमः ॐ प्रेममोहाय नमः ॐ शत्रुच्छेदनाय नमः ॐ सुन्दरीनाथाय नमः ॐ योगालिङ्गनपराय नमः ॐणदात्रे नमः